सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। महामेधावी। जर्मन् देशे ग्रामप्रदेशे कश्चन प्राथमिकः विद्यालयः। अन्तिमावधौ अध्यापकः न आसीत् कस्याञ्चित् कक्ष्यायाम्। अतः सर्वे छात्राः महान्तं कोलाहलं कुर्वन्तः आसन्। अतः मुख्याध्यापकः दण्डं गृहीत्वा कक्ष्यां प्राविशत्। तस्य दर्शनेन सर्वे छात्राः तूष्णीम् अभवन्। प्रधानाध्यापकः छात्रान् दण्डयितुम् ऐच्छत्। अतः सः छात्रान् आदिष्टवान्, भोः, सर्वैः एकतः 100पर्यन्तं लेखनीयम्। ततः सर्वेषां सङ्कलनं कृत्वा योगः लेखनीयः। तदनन्तरमेव भवन्तः गृहं गन्तुम् अर्हन्ति। यः शीघ्रं लिखेत् सः शीघ्रमेव गन्तुम् अर्हति इति। सर्वे छात्राः झटिति लेखने उद्यताः अभवन्। सर्वेषामपि महती चिन्ता, न ज्ञायते एतदर्थं कियान् समयः अपेक्ष्येत इति। किन्तु तेषु एकः छात्रः लेखनारम्भम् अकृत्वा वातायने दृष्टिं निधाय चिन्तने मग्नः अभवत्। निमेषद्वयाभ्यन्तरे तत्र नेत्रे सन्तोषेण विशाले जाते। सः दक्षिणहस्तम् उन्नीय अपृच्छत्, आचार्यवर्य, उत्तरं यदि उच्येत तर्हि किमहं गृहं गन्तुं शक्नुयाम्? निश्चयेन, किन्तु सङ्कलनं किं त्वया कृतम्? आम्, उत्तरमपि सिद्धम् अस्ति। दर्श्यताम् उत्तरम्। मया न लिखितं, मनसि एव सङ्कलनं कृतम्। अतः अहम् उत्तरं वदामि, छात्रः अवदत्। अस्तु, अत्र मत्समीपम् आगत्य वद। छात्रः गुरोः कर्णे उत्तरम् अवदत्। साधु इति गुरुः यावत् अवदत् तावता छात्रः स्यूतम् उन्नीय ततः निर्गतः आसीत्। अन्ये छात्राः दीर्घकालं यावत् श्रमं कृतवन्तः, तथापि योग्यम् उत्तरं लिखितुं तैः न शक्तम्। अन्ते गुरुः एव करुणया तान् गृहं प्रति प्रेषितवान्। अनन्तरदिने सः तं छात्रम् आहूय अपृच्छत्, भोः, तावता शैघ्र्येण त्वया कथं सङ्कलनं कृतम्? तदा सः छात्रः समन्दहासम् अवदत्, गुरुवर्य, 100पर्यन्तानां सङ्ख्यानां सङ्कलनं करणीयं ननु? आदौ मया प्रथमान्तिमयोः योजनं कृतम्, ततः द्वितीयोपान्त्ययोः योजनं कृतम्, अनन्तरं तृतीयायाः अन्त्यात् पूर्वस्याः च योजनं कृतम्। तद्यथा 1 + 100 = 1,100, 2 + 99 = 1,100, 3 + 98 = 1,100। एतस्मात् 50 युगलानि प्राप्तानि। सर्वेषां युगलानां सङ्कलनं तु 1,100। अतः 50 युगलानां सङ्कलनं तु 1,100 × 50 = 50,500। एतत् सर्वं मया मनसि एव कृतम्। छात्रस्य बुद्धिमत्तां दृष्ट्वा हृष्टः अध्यापकः अवदत्, वत्स, महामेधावी असि। त्वम् अग्रे निश्चयेन महतीं कीर्तिं प्राप्स्यसि। सः एव बालः भाविनीकाले महाभौतविज्ञानित्वेन ख्यातः अभवत्। तस्य नाम कार्ल् फ्रेडरिक् गास् इति।